मित्राणि नमः संस्कृताय सम्प्रति वार्ताः श्रूयन्ताम्। दक्षिणस्य पञ्चराज्येषु प्रधानी नवदेहली अस्मिन् लोकसभा निर्वाचने भारतीय जनता पक्षस्य विजयम् ऐतिहासिकम् औन्नत्यं नेतव्यम् इति उत्साहे विद्यमानः प्रधानी श्री नरेंद्र मोदी निर्वाचन दिनाङ्कस्य घोषणात् पूर्वमेव सततं 5 दिनानि दक्षिण भारते प्रचार कार्यक्रमे भागम् ऊढवान्। 63,100 इति लोकसभा स्थानयुते दक्षिण भारते 5 राज्येषु मोदिना प्रचार कार्यं गुरुवासरे आरब्धम्। मंगलवासर पर्यन्तं प्रधानी दक्षिण भारते भविष्यति। शुक्रवासरे प्रधानी तमिलनाडु केरल प्रान्तयोः निर्वाचन समावेशे भागी भूत्वा तेलंगाना राज्ये मार्ग शोभायात्रां च अकरोत्। शनिवासरे नागर कर्नूल कर्णाटकस्य कलबुर्गी नगरयोः समावेशे भागी अभवत्। कलबुर्गी नगरे लक्षाधिक भारतीय जनता पक्षस्य अनुयायिनो पुरतः मोदी कन्नड़ भाषायां भाषणस्य प्रारम्भम् अकरोत्। शिवशरण बसवेश्वराणां प्रदेशः कलबुर्गी जनेभ्यः नमस्कारः इति अवदत्। कांग्रेस सर्वकारः कर्णाटक राज्यम् एटीएम इति चिन्तयते। अन्यजनानां कोशं पूरयितुं कांग्रेस कर्णाटकस्य उपयोगः कृतोऽस्ति इति कांग्रेस पक्षं दूषितवान्। भानुवासरे तेलंगाणस्य जगतिमाल नगरस्य समावेशे कोयम्बत्तूरु मध्ये शोभायात्रां च कृतवान्। मंगलवासरे केरल प्रान्तस्य पालक्काड मध्ये मार्ग शोभायात्रायां भागी भविष्यति। तमिलनाडु प्रान्तस्य सेलम नगरे निर्वाचन समावेशे प्रधानी भागं वक्ष्यति। श्रोतारः गृहीतः असाध्यं साधितं मोदिना अहमदाबाद असाध्यानि इति बहुभिः परिगणितानि नैकानि कार्याणि प्रधानिना नरेंद्र मोदिना साधितानि इति गृहसचिव अमित शाह वर्यः अब्रवीत्। जम्मू काश्मीर प्रदेशाय प्रदत्तः विशेषाधिकारः स्थगितः। एका श्रेणी एकं निवृत्तवेतनम् इति योजना च अनुष्ठापिता। सर्वाः अपि अभिवृद्धि योजनाः निर्दिष्ट समये समापिताः। यासां योजनानां भूमि पूजां भारतीय जनता पक्षः अकरोत् तासां योजनानां सम्पूर्णता अस्माभिः साधिता। राम मन्दिरस्य निर्माणं तु असाध्यम् आसीत्। एवमेव पेयजल संपर्क साधनम् अपि महत् आसीत् इति सः प्राशंसत्। प्रिय श्रोतारः अग्रे सरामः। लोकसभा निर्वाचनं 24,200 समय सारिणी घोषणा जून 4 फलितांश नवदेहले बहुनिरीक्षितस्य राजकीय महासमरस्य लोकसभा निर्वाचनस्य निर्वाचनाधिकारिणो सर्वसिद्धतां कृत्वा नवदेहल्याः विज्ञान भवने सभां कृत्वा दिनाङ्कम् अघोषयन्। मुख्य निर्वाचन आयुक्तेन सह आयुक्तो वार्तागोष्ठ्याम् आस्तां 7 स्तरेषु लोकसभा निर्वाचनं भविष्यति। निर्वाचन दिनांक पट्टिका यथा अत्र दृश्यते। अप्रैल मासस्य 90 तथा 2,200 इति क्षेत्राणि। एवं प्रकारेण अप्रैल 89 क्षेत्राणि एवं प्रकारेण भवन्तः अवगन्तुं शक्यन्ते। लोकसभा निर्वाचनानि भविष्यन्ति। सर्वक्षेत्राणां फलितांशः वर्तते।
सर्वक्षेत्राणां फलितांशः जून 4 दिनांके भविष्यति। प्रिय श्रोतारः, अग्रे सरामः। अन्वेषणं भवेत् बेंगलुरु निर्वाचन धनपत्र द्वारा राजकीय पक्षाः विपुलतया धनं समग्रहणन्। तद्विषये सर्वोच्च न्यायालयस्य नेतृत्वे उन्नतस्तरस्य अन्वेषणं भवेत् इति कांग्रेस पक्षस्य अध्यक्षः मल्लिकार्जुन खर्गे वर्यः आग्रहम् अवकाशयत्। शुक्रवासरे पत्रिकागोष्ठ्यां सः अवादीत्। सः वदन् निर्वाचन धनपत्र द्वारा संगृहीतस्य धनराशेः विचाराः सर्वोच्च न्यायालयस्य मध्यप्रदेशेन बहिः प्रकटिताः। भारतीय जनता पक्षः निर्वाचन धनपत्र व्यवस्थायाः दुरुपयोगं कथम् अकरोत् इति विचारः अधुना सर्वैरभिज्ञातः अस्ति। अतः अस्मिन् विषये सर्वोच्च न्यायालयः उन्नतस्तरस्य अन्वेषणं विधाय क्रमं स्वीकुर्वीत। नरेंद्र मोदी सर्वदा नाहं धनं खादामि न खादनाय अवकाशं ददामि इति ब्रवीति, परम् अधुना तस्य पक्षस्य नैजं स्वरूपं बहिः आगतम् इति अभिप्रायः। श्रोतारः, अग्रे सरामः। सैन्यस्य प्रत्यागमनं मालद्वीप समुदाये लघुर्ध्वाटिकानां निर्वहणे प्रवृत्तानां भारतीय सैनिकानां प्रथमः गणः भारतं प्रत्यागच्छत् इति शुक्रवासरे केन्द्र सर्वकारः असूचयत्। माल्दीव्स् अध्यक्षः मोहम्मद मुइज्जुः स्वदेशात् बहिर्गन्तुं भारतीय सैन्यम् आदिष्टवान् आसीत्। एतदर्थं मार्च 10 दिनाङ्कस्य मितिं च अकरोत्। गतवर्षे नवेम्बर मासे अध्यक्षस्थानं मुइझु स्वीकरणानन्तरं भारतस्य सेनाकर्मकरान् देशात् बहिः प्रेषयिष्यामि इति घोषितवान् आसीत्। श्रोतारः, अग्रे सरामः। बीआरएस नायिका बंधने भाग्यनगरं हैदराबाद। देहल्याः मद्यनीति प्रकरण संदर्भे भारत राष्ट्र समितेः नायिकां तेलंगाणस्य पूर्वतन मुख्यमन्त्रिणो के चंद्रशेखर राव वर्यस्य पुत्री के कवितां निर्देशनालयः तस्याः गृहे अबध्नात्। आयकर विभागः ईडी निर्देशनालयस्य च अधिकारिणः कर्गजपत्राणि परिशील्य ततः स्ववशे स्वयकुर्वन् देहली मध्ये इतोपि विचारणा करिष्यते इति सूचितम्। मद्यनीति प्रकरणे साउथ ग्रुप भागरूपेण प्रमुख पात्रे कविता आसीत्। हैदराबाद उद्यमी शरत रेड्डी वाईएसआर कांग्रेस सांसद मागनून श्रीनिवासलु रेड्डी तस्य पुत्र राघवस्य प्रकरणेऽस्मिन् भागिनो इति ज्ञायते। अग्रे सरामः। निर्वाचनस्य नीति संहिता। सर्वकारः सचिवाः अनुदानम् आश्वासनाः न प्रदद्युः। शंकुस्थापनाम् उद्घाटनां चालना कार्यक्रमान् न कुर्युः। मतदातॄणाम् उपरि प्रभावकरणस्य उद्योग नियुक्तिं न कुर्युः। एतां नीति संहितां शासकाः सचिवाः अभ्यर्थिनश्च पालयेयुः। एतद् अतिरिच्य कोऽपि तथा करोति चेत् निर्वाचनायोगं प्रति नागरिकाः सूचयितुं प्रभवन्ति। लोकसभा निर्वाचनस्य दिनाङ्क घोषणेन चतुर्णां राज्यानां विधानसभाया निर्वाचनस्य दिनाङ्कोऽपि घोषितः। प्रशासनपक्षेण निर्वाचन कार्याय सर्वकारीय वाहनानाम् अन्य सेवानां च उपयोगः कर्तुं न शक्यते। सर्वकारीय धनेन विज्ञापिकानां प्रदानं न कार्यम्। सर्वकारीय माध्यमे सर्वकारस्य साधनादि विषये लेखन प्रकटनादिकं न वर्तते। श्रोतारः, अग्रे सरामः। जलांतर्गामी लोहपथयान संचारः।
कोलकाता देशस्य प्रथमं जलान्तर्गामी लोहपथयानं सञ्चाराय मुक्तम् अभवत्। प्रयातारः प्रथमं प्रयाणं कृत्वा समदुष्य प्रयाणस्यादौ प्रयातारः वन्दे भारतं भारतमात्रे जय इति घोषणम् अकुर्वन्। सर्वत्र मार्गे दीपाः स्थापिताः अवर्तन्त। भारतदेशः यथा गर्वम् अनुभवेत् तथा मोदिः अकरोत् इति धन्यवादः इति एकः प्रयाता अवदत्। जलान्तर्गामिनी सञ्चाराय अहम् उत्सुकः इति अपि कश्चन अवादीत्। प्रियश्रोतारग्रे सरामः। वेतनं न प्राप्नोति। इस्लामाबाद पाकिस्तानस्य नूतनाध्यक्षः आसिफ अली जरदारी देशे आर्थिकी दुःस्थितिर्वर्तते इति अधिकारावधौ वेतनं न प्राप्नोमि इति अघोषयत्। अध्यक्षीय कार्यालयः पाकिस्तान देशः आर्थिक संकटे वर्तते तदा वेतन प्राप्तिः न समीचीना। देशस्य वित्तीय स्थितो भारो न स्थापनीयः। एतद्दिशि मम अधिकारावधौ वेतनं न स्वीकरिष्यामि इति अध्यक्षाभिप्रायं प्राकाशयत्। एतेन सह सचिवः मोहसिन नक्वीरपि वेतनं न प्राप्नोमि इति असूचयत्। आधारपत्रस्य निःशुल्क नवीकरणं विस्तृतं नवदेहली। देशस्य नागरिकेभ्यः प्रदत्तस्य आधारपत्रस्य नवीकरण अवधि देशस्य नागरिकेभ्यः प्रदत्तस्य आधारपत्रस्य नवीकरणावधिं राष्ट्रीय सूच्यपत्र प्राधिकारः जून मासस्य 14 दिनाङ्कपर्यन्तं विस्तरणं कृत्वा आदेशं प्राकाशयत्। मैं आधार इति नामके जाल प्रवेश मध्ये निःशुल्क रूपेण आधार नवीकरणाय डिसेम्बर 14 अंतिम दिनाङ्कः आसीत्। अनन्तरं शुल्क सहिताय नवीकरणाय अवकाशः प्रदत्तः अवर्तत। परम् इदानीं निःशुल्क नवीकरणावधेः जून 14 पर्यन्तं विस्तारिता। सैवैषा मई आधार नाम के जाल प्रवेशे उपलभ्यते। आधार कार्यालयं प्रति नवीकरणाय सूचित शुल्कं प्रदातव्यं। श्रोतारग्रे सरामः। अग्नि पंच यशस्वी सीना राणी नवदेहली मिशन दिव्यास्त्रम् इत्येव ख्यातिं प्राप्तायाः MIRV तंत्रज्ञानस्य अग्नि पंच क्षिपणेः यशो भूमिकायां सीना राणी इति विज्ञानिन्याः अधिक श्रमो वर्तते। सीना राणी 99-90 वर्षात् एव अग्निक्षिपणेः अभिवर्तन योजनायां भूत्वा सद्य प्राप्ते यशसे प्रमुखा कारणीभूता। सीना तिरुवनन्तपुरस्य महाविद्यालये अभियान्त्रिक पदवीं सम्प्राप्य विक्रम साराभाई बाह्याकाश केन्द्रे 8 वर्षकालं सेवाम् अकरोत्। 98-90तमे वर्षे पोखरान अण्वस्त्र परीक्षायाः अनन्तरं रक्षणा संशोधनाभिवृद्धि संस्थायां प्रवेशम् अलभत। ततः अग्निसरणेः क्षिपणी निर्माणम् उड्डयनं निर्वहणाक्षेत्रे च कार्यं कृत्वा शक्तिकेन्द्रस्य इन्धनम् इति ख्यातिम् अलभत। सद्य एषा भाग्यनगरे DRDO सुधारितोपकरणानां प्रयोगालये कार्यं निर्वहन्ती वर्तते। भारतराष्ट्रस्य अण्वस्त्र पितामहः डॉक्टर APJ अब्दुल कलाम वर्यः प्रथमं विक्रम साराभाई केन्द्रे भूत्वा ततः DRDO प्राविशत्। सीनापि कलाम इव विक्रम केन्द्रतः DRDO प्रति प्रयाणं कृतवती। अग्निपुत्रे TC थॉमस अपि एतस्यै प्रेरणादात्री वर्तते। प्रिय श्रोतारग्रे सरामः। राष्ट्र निर्माण क्षमो मोदी वर्य एव डॉक्टर VD हेगड़े महर्षि। सर्वे क्षणैः आगामिषु लोकसभा निर्वाचनेषु मोदी विजयः सूचितः।
सर्वेक्षणैः आगामिषु लोकसभा निर्वाचनेषु मोदी विजयः सूचितः। वार्ता बहून् अर्थान् व्याहरति। एषमस्ते मातार्जने मोदीवर्यः प्राक् साधितं विक्रमं साधयित्वा विजयी भवति इति उच्यते। प्रतिपक्षाणां नेतृषु वर्चस्वितायां विश्वसनीयतायां च न कश्चित् मोदीवर्यम् अतिशयते। यद्यपि राहुलेन अस्मिन् विषये बहु यतितं तथापि फलावाप्तिर्नाभूत्। मोदिः विरोधिनं परिसरं निर्मातुं यत्ने कृतेपि सोऽस्ति मोदीकृतो मोदीवर्येण। इंडियाख्य पक्षसमूहो मोदीवर्यं प्रधानमन्त्रिपदात् च्यावयितुम् अलम्बलो भविष्यति इति यत् प्रश्नस्य उत्तरम् अन्विष्यन्ति मतदातारः विकसित भारत निर्माणाय सततं यतमानं मोदीवर्यम् एव गृह्णवति इति प्रतिभाति। मया एतावत् कृतम् एतावत् च कर्तव्यम् अस्ति इति प्रोच्य मतदातॄणां मनांसि प्रवेष्टुं मोदीवर्यस्यमोन्यः कश्चित् नास्ति। एकतो भारत संस्कृतेः पुनर्जागरणम् अन्यतो भारतस्य अर्थव्यवस्थां कृत्स्ने जगति तृतीयं स्थानं प्रापयितुम् अविरतो यत्नः च मोदी विजयं दृढीकुरुतः इति मनोमय। प्रिय श्रोतारः, अद्यतनीया वार्ता अत्रैव समाप्यते। मिलामः पुनः अभिनववार्ताभिः सह श्वः। तावत् मङ्गलं भवतु। नमः।